अथ सप्ततितमः सर्गः। तौ तु तत्र स्थितौ दृष्ट्वा भ्रातरौ रामलक्ष्मणौ बाहुपास परिक्षिप्तौ कबन्धो वाक्यमब्रवीतु तिष्ठत किं नु मां दृष्ट्वा क्षुतार्थं क्षत्रियर्षभौ आहारार्थं तु संतिष्टौ दैवेन गतचेतसौ। तच्छ्रुत्वा लक्ष्मणो वाक्यं प्राप्तकालं कितं तथा उवाचातिं समापन्नो विक्रमी कृतलक्षणः त्वां च मां च पुरा तूर्णमादत्ते राक्षसाधमः तस्मादसि व्यामस्यासु पाहु चिन्तावहै गुरु भीषणोऽयं महाकायो राक्षसो भुजविक्रमः लोकं यतिजितं कृत्वा ह्याहं हन्तुमिहेश्चसि निश्चेष्टानं वधो राजन् कुत्सितो जगतीपतेः क्रतुमध्योपनीतानां पशूनापिव राघव। एतत् संजल्पितं श्रुत्वा तयोः क्रुद्धस्तु राक्षसः विधार्यास्यं तदौ एतत् संजल्पितं श्रुत्वा तयोः क्रुद्धस्तु राक्षसः विधार्यास्यं तदा रौद्रस्तौ भक्षयितुमारभतु ततस्तौ देशकालग्नौ खड्गाभ्यामेव राघवौ अश्चिन्ततां सुसंविग्नौ बाहु तस्यां सदेशितः दक्षिणो दक्षिणं बाहुमसक्तमसिना ततः चिचेदरामो वेगेन सव्यं वीरस्तु लक्ष्मणः सपपातमहाबाहुश्चिन्नबाहुर्महास्वनः कं च कां च दिशश्चैव न दयं चलतो यथा सनिकृतौ भुजौ दृष्ट्वाहं शोणितौ कपरिप्लुतः दीनः पप्रश्चतौ वीरौकौ युवामिति दानवः। इति तस्य ब्रुवाणस्य लक्ष्मणः शुभलक्ष्मणः सशंस राघवं तस्य कबन्धस्य महात्मनः। अयमिक्ष्वाकुदायादो रामो नाम जनैः श्रुतः अस्यैवावरजं विद्धि प्रातरं मां च लक्ष्मणम् अस्य देवप्रभावस्य वसतो विजनीवने रक्षसापकृता पत्नी यामिश्चन्ताविहौ गतौ त्वं तु को वा किमर्थं वा कबन्धसदृशो वने आस्यो नो रसि दीप्तेन भग्नजघ्नो विवेष्टसि एवमुक्तः कबन्धस्तु लक्ष्मणेनोत्तरं वचः उवाच परमप्रीतस्तदिन्द्रवचनं स्मरन् स्वागतं वां नरव्याघ्रौ दिष्ट्या पश्यामि चाप्यहं दिष्ट्या चेमौ निकृतौ मे युवाभ्यां पाहुबन्धनौ विरूपं यश्च मे रूपं प्राप्तं ह्यविनयाद्यता तन्मे शृणु नरव्याघ्रतत्त्वतस्यंसतस्तव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे सप्ततितमः सर्गः।